सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सप्तमस्य दशकस्य तृतीयः श्लोकः। कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षोद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यं वर्षसहस्रमात्ततपसा तेन त्वमाराधितस्तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम्। पदच्छेदः। कः असौ माम् अवदत् पुमान् इति जलापूर्णे जगन्मण्डले दिक्षु उद्वीक्ष्य किमपि अनीक्षितवता वाक्यार्थम् उत्पश्यता दिव्यं वर्षसहस्रम् आत्ततपसा तेन त्वम् आराधितः तस्मै दर्शितवान् असि स्वनिलयं वैकुण्ठम् एकाद्भुतम्। अन्वयः। कः असौ पुमान् माम् अवदत् इति जलापूर्णे जगन्मण्डले दिक्षु उद्वीक्ष्य किमपि अनीक्षितवता वाक्यार्थम् उत्पश्यता दिव्यं वर्षसहस्रम् आत्ततपसा तेन आराधितः त्वं स्वनिलयम् एकाद्भुतं वैकुण्ठं तस्मै दर्शितवानसि। भगवान् विष्णुः तपसे प्रेरणां कुर्वन् तप तप इत्येवम् आकाशवाणीं धातारं श्रावितवानिति वयं ज्ञातवन्तः। तद्वचनानन्तरं धातुः प्रवृत्तिमाह वाणी श्रवणोत्तरं किं सञ्जातमिति आह। कः असौ पुमान् माम् अवदत्। कः असौ विप्रकृष्ट देशवर्ती दूरदेशवर्ती कश्चित् अन्तर्हितः कः असौ पुमान्। व्यक्तस्य वचसः श्रवणात् कोऽपि वक्ता अस्तीति तेन अनुमीयते। वचनश्रवणेन तथाविधः कश्चित् वक्ता उच्चारयिता पुमान् अनुमीयते इति भावः। कः असौ पुमान्। पुमान् पुरुषः पुंसशब्दः पुमान् पुमांसौ पुमांसः। कः असौ पुमान् माम् अनारब्धसर्गक्रियम् मां तप तप इति अवदत् अकथयत्। धाता चिन्तयति मया न कोऽपि सृष्टः मत्सृष्टेः पूर्वं कोऽपि आसीद् वा को वा असौ पुमान् कः माम् ईदृशीं गिरम् उक्तवान्। अवदत् इत्यत्र वधुव्यक्तायां वाचि इत्यस्मात् लङ्लकारे परस्मैपदे प्रथमपुरुष एकवचनं रूपम्। व्यक्तस्य वचसः श्रवणात् कोऽपि वक्ता अस्ति इति अनुमीयते अतः सः द्रष्टव्यः इति एवं विचिन्त्य जलापूर्णे जगन्मण्डले सति जलेन आसमन्तात् पूर्णे सति जलमात्रशेषे जगन्मण्डले सति जगति सति जगन्मण्डले जगतां मण्डले चक्रवाले लोकानां समूहे जगन्मण्डले जलापूर्णे सति दिक्षु उद्वीक्ष्य दिक्षु चतसृषु दिक्षु उद्वीक्ष्य शिरः उन्नमय्य दृष्ट्वा तप तप इति यः उक्तवान् सः द्रष्टव्यः इति वक्तुः दिदृक्षया कः वदति इति जिज्ञासया वक्तृदर्शनोत्साहेन सम्यगवलोक्य किमपि अनीक्षितवता किञ्चिदपि अत्र अपिशब्दप्रयोगेन न केवलं वक्तारं किन्तु जलपरिपूर्णे जगन्मण्डले किञ्चित् वस्त्वन्तरमपि न दृष्टवान् इत्यर्थः व्यञ्ज्यते। किमपि अनीक्षितवता न ईक्षितवता अदृष्टवता अनवलोकितवता वक्तृ दिदृक्षया स्वस्थानात् उत्थाय
परिक्रामन् मुखमुन्नमय्य अवलोक्य किमपि अनीक्षितवता तेन न केवलं वक्तारं पुमांसं जलात् अन्यत् किञ्चिदपि वस्तु अदृष्टवता तेन धात्रा पुनः तद् वाक्यार्थं तप तप इति वाक्यस्य अर्थः कः इति तपश्चरणं मदिष्ट साधनम् इत्येवं रूपम् अर्थं मया तपः करणीयम् इति ज्ञात्वा तपसः सृष्टेः सामर्थ्यं भविष्यति इति मां प्रति इदम् ईश्वरप्रेरणमिति निश्चिन्वानेन तेन इत्यर्थः वाक्यार्थम् उत्पश्यता निश्चिन्वता जानता वाक्यार्थम् अधिगच्छता त्वं तपश्चर ततः ते सृष्टिसामर्थ्यं भविष्यति इति मां प्रति इदम् ईश्वरप्रेरणम् इति निश्चिन्वानेन धात्रा स्वधिक्ष्ण्यमेव स्वस्थानमेव अधिष्ठाय दिव्यं वर्षसहस्रं दिव्यानां वर्षाणां सहस्रम् अत्र मनुष्याणां संवत्सरः नास्ति देवानाम् अस्ति देवानां कालगणना भिन्ना खलु दिव्यं वर्षसहस्रम् इत्यत्र कालाध्वनोरत्यन्तसंयोगे इति सूत्रेण द्वितीया विभक्तिः दिव्यं वर्षसहस्रम् आत्ततपसा आत्तं स्वीकृतम् अनुष्ठितं तपः आत्ततपाः तेन आत्ततपसा तेन तादृशेन आङ् उपसर्गपूर्वक दा धातोः ता प्रत्ययः आत्तम् आत्ततपसा तेन विधिना ब्रह्मणा आराधितः सेवितः पूजितः त्वं वैकुण्ठवासी भगवान् विष्णुः स्वनिलयं स्वस्य निलयं स्ववासस्थानं स्वधिक्ष्ण्यभूतं त्वं स्वनिलयं वैकुण्ठं तस्मै दर्शितवान् वैकुण्ठं किं विधमस्ति एकाद्भुतम् एकम् अद्भुतम् अत्यद्भुतम् एकं मुख्यम् आश्चर्यम् अद्वितीयं विस्मयाश्रयम् इति यस्मात् अद्भुतान्तरं नास्ति तदेकाद्भुतम् अनेन वैकुण्ठस्य विशेषमाह विस्मयालम्बनं वैकुण्ठं वैकुण्ठाख्यं लोकं तस्मै कस्मै विधये ब्रह्मणे त्वं दर्शितवानसि प्रदर्शितवान् नारायणीये सप्तनवतितमे दशके वैकुण्ठप्रतिपादनश्लोकोऽस्ति त्रंशीयेऽस्मिन् सत्यलोके विधिहरिपुरभिन्मन्दिराणि ऊर्ध्वमूर्ध्वं तेभ्योऽप्यूर्ध्वं तु मायाविकृति विरहितो भाति वैकुण्ठलोकः इति भागवते किम् उच्यते निशम्य तद्वक्त्रदिदृक्षया दिशो विलोक्य तत्रान्यदपश्यमानः स्वधिक्ष्ण्यमास्थाय विमृश्य तद्धितं तपस्युपादिष्ट इवादधे मनः निशम्य श्रुत्वा तद्वक्त्रदिदृक्षया तस्य वक्तुः दिदृक्षया वक्तारं द्रष्टुमिच्छया दिक्षु दिशः अवलोक्य विलोक्य तत्र अन्यद् अपश्यमानः किमपि अदृष्ट्वा स्वधिक्ष्ण्यं स्वस्थानमास्थाय तद्हितं योग्यम् उपादिष्टः इव विमृश्य विज्ञाय तपसि मनः आदधे तपः आचरितुं निश्चितवान् अग्रे दिव्यं सहस्राब्दम् अमोघदर्शनो जितानिलात्मा विजितोभयेन्द्रियः अतप्यतस्म अखिललोकतापनं तपस्तपीयास्तपतां समाहितः अमोघदर्शनः समाहितः जितानिलात्मा विजित उभयेन्द्रियः तपतां तपीयान् ब्रह्मदेवः ब्रह्मदेवस्य विशेषणानि एतानि
ब्रह्मदेवः दिव्यं सहस्राब्दम् अखिललोकतापनं तपः अतप्यत। तपः आचरितवान्। अस्तु, नारायणीयश्लोकसारं पश्यामः। अनारब्धसृष्टिक्रियं मां कोऽसौ पुमान् तप तप इत्येवं तपश्चरणाय प्रेरितवान् इत्येवं विचिन्तयन् धाता आसमन्तात् जलेन परिपूर्णे जगन्मण्डले वक्तारं दिदृक्षुः सन् अवलोकितवान्। तथापि किञ्चिदपि अनवलोकितवता तप तप इति वाक्यार्थस्मरणया कृततपसा विधिना सेवितः भगवान् विष्णुः तस्मै स्वावासभूतम् आश्चर्यकरं वैकुण्ठाख्यं लोकं दर्शितवान्। कोऽसौ मामवतत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षोद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यं वर्षसहस्रमात्ततपसा तेन त्वमाराधितस्तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।